நமஸ்காரம் என் பேர் பிரியதர்ஷினி சுந்தர் நான் சென்னையில் இருக்கேன் எனக்கு கோவை போனா மேம் கிட்ட தான் நான் வந்து நாராயணியம் கற்றுக்கிறேன் அவ ரொம்ப நான் எளிய நடையில் ரொம்ப நல்லா சொல்லித்தரா எனக்கு புரிகிற மாதிரி ஒரு ஒரு தசகத்துக்கும் ஸ்லோகத்துக்கும் அர்த்தம் சொல்லி அதுக்கா கிருஷ்ணரே நமக்கு கூடவே இருக்க மாதிரி கதைகள் எல்லாம் சொல்லி ரொம்ப நல்லா சொல்லித்தரா அவள்கிட்ட கேட்கறதுக்கும் படிக்கிறதுக்குமே ஒரு பாக்கியம் பண்ணியிருக்கணும் அந்த பாக்கியம் எனக்கு கிடச்சிருக்கு நான் எதுலேருந்து இப்போ ரெண்டு தசகம் படிக்க போகிறேன் அது முதல்ல பத்தொன்பதாவது தசகம் प्रसेद सर्व चरित्रं प्रदोस्तु नप्त प्रदु धर्म कर्म प्रासीन बरहिर युवदो सदत्रुदो प्रसेद सो नाम सुदेस सुदान अजी जनत्वत करुना गुरानी वे पिदुसी सुरुक्षा निरदस्य सासनात बवत्त बस्या निरदाद साबिते वयोनिधिं पश्चिममेद्यतत्तडे सरोवरं सन्दतृसुर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भवत् सेवकदर्शनादकृतः स्तव जबंदस्तमी जलांधरे मासे विक्षदाुधम सवत्सुगास्वादर सादमीश्वीयान बभूव कालो ध्रुववन्न सीता तपो बीरेशा मदिमात्रवर्ति सयज्ञिंसा निरदो बिभाता पिता विदेशा गृहयाद नारद प्रदर्शितात्मा भवदात्मदां ययौ कृपा बलेनैव पुरप्रसेदसां प्रकाशमाकापदकेन्द्रवाहनः विराजिचक्रादिवरायुधां सुभिर्पुजाभिरष्टाभिरुदिञ्जियुधिः प्रसेदसां तावदयासतामपि त्वमेव कारुण्यपराद्बरानदाः शिवाय देहि मां भवद्वसौ कामदा अवाभ्यगान्दां दनयां महीरुहां दयारमत्वं दशलक्षवत्सरीं सुदोसु दक्षोऽनुदक्षणा च मां प्रयास्य देदीन्यकदो मुदैवदां तदश्च देवोदलरोदिनस्तरुन् कृदादहन्दो द्रुहिणेन वारितः द्रुमैश्च दत्तां दनयामवाव्यदां वदुक्तकालं सुखिनोभिरेमि रे अवाव्यदक्षं ससुधं सुकृदाद्वराः प्रसेदसो धिया ಅವಾಪುರಾನಂದ ಪುರಂದ ಪದ ದಧ ಾ ನಾರಾಯಣ ಅಖಿಲ ಗುರುಗವನ್ ನಮಸ್ತೆ ಸರ್ವತ್ರ ಗೋವಿಂದ ನಾಮ ಸಂಕೀರ್ತನ ಗೋವಿಂದ ಗೋವಿರಋಷಭದೇವಚರಿತ ಪ್ರಿಯವರ ಪ್ರಿಯಪುತ್ರಭೂತ ಆಗ್ನೆತ್ರ त्वां दृष्ट्वा निष्टदमिष्टिमध्ये तवैव दुष्ट्यै कृदयज्ञकर्मा अभिष्टुदस्तत्र मुनीश्वरैस्त्वं राज्ञस्वदुल्यं सुदमर्तया मनः स्वयं जनिष्येऽहमिधि प्रवाणः तिरोददा विश्वमूर्ते मद मेरुदेव्यादो प्रभाविदाशेष अलोकसमुण प्रभाव प्रभाविदेशन प्रमोद सर्व गोविंदनाम संकर्तनम गोविंद गोविंदीराज बार निदायनाभिसह मेरुदेव्यां तपोवनं प्राभ्यभवन्निषेवी कदकिलानन्दपदं पदं ते इन्द्रस्त्वदुर्दकर्षकृदकमर्षाद् ववर्षनास्मिन्न जनाबवर्षे यदा तदा त्वं निजयोगशक्त्या सवर्ष मे न्यतता सुवर्ष जितेन्द्र दमणी जयंतीहन्ना सोबी अजीजनस्त्र सदम दनुजान यशा नवा भवन योगी वरा नवाण्ये पालयन् पारदवर्क्षण्डान् सैकाद्वसीदिस्तव शेषपुत्रा तभो बलाद्भूसुरभूय मीयुः उक्त्वा सुदेव्योदमुनिस्त्रमध्ये भ्रक्तिभक्त्यन्विधमुक्तिमार्गं स्वयं कदः पारमहंस स् यव्वरुतिम अदा जडोन मत्त भिसास शर्यम परात मबुदो भी परोबदेसम गुरवन बावान सर्व निरस्य मान विगारहीनो विचाचारकृदस नाम मही महीनात्मा रसाना साबिलीना सयुव्रतम को मृगकाकशर्यां शिरं सरन्नाव्य परं स्वरूपं तवा हृदांग कुडकासलेद्वं तापात्म पाप गुरुवादन अदह श्री हरये नमः सर्वत्र गोविंद नाम संकीर्तनं गोविंदा गोविंदा